कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ॐ नमो भगवते वासुदेवाय। अथ विंशोऽध्यायः। शौनक उवाच महिं प्रतिष्ठामध्यस्य शौते स्वायम्भो मनुः कान्यन्वतिष्ठद्वाराणि मार्गायावरजन्मनां छत्ता महाभागवतः कृष्णस्यैकान्तिकः सुहृदि यस्तत्याजाग्रजं कृष्णे सापत्यमघवानिति द्वैपायनातनवरो मयद्वेतस्य देहजः सर्वात्मनाश्रितः कृष्णं तत्परां शाप्यनुव्रतः किमन्वपृच्छन्मैत्रेयं विरजास्तीर्थसेवया उपगम्य कुशावर्त आसीनं तत्त्ववित्तमं तयोः संवदतोः सूत प्रभृत्या ह्यमला कथा आपो गङ्गा इवागग्निर्हरेः पादाम्बुजाश्रयाः तानः कीर्तय भद्रं ते कीर्तन्योदारकर्मणः रसज्ञः को नु तृप्येत हरिलीलामृतं पिबन् एवमुग्रश्रवः पृष्टः ऋषिभिर्नैमिषायनैः भगवत्यर्पिताध्यात्मस्तानाः श्रूयतामिति। सूत उवाच हरिर्धृता क्रोडतनोऽश्वमायया निशम्य गोरुतरणं रसातलात् लीलां हिरण्याक्षमवज्ञयातं सञ्जातः हरिशो मुनिमाभारतः। विदुर उवाच प्रजापतिपतिः सृष्ट्वा प्रजासर्गे प्रजापतिन् किमारभत मे ब्रह्मन् प्रबृह्य व्यक्तमार्गविद् एमरीच्यादयो विप्रा यस्तु स्वायम्भो मनो ते वै ब्रह्मणादेशात् कथमेतदभावयन् स द्वितीया किमसृजन् स्वतन्त्रा उत कर्मसु आहो श्रुतिसम्मता सर्वा इदं स्म समकल्पयन्। मैत्रेय उवाच दैवेन दुर्वितर्केण परेणानिमिषेण च जातक्षोभाद् भगवतो महानासीद् रजा प्रधानान्मातस्त्रिलिङ्गो दैव चोदितात् जातः ससर्जभूतादिर्व्यदादीनि पञ्चश तानि चैकैकसहस्रष्टु मसमर्थानि भौतिकं सम्भृत्य दैवयोगेन हैममण्डमवासृजन् शोषयिष्ठाब्धिसलिले आण्डकोशो निरात्मकः साग्रं वै वर्षसहस्र मन्ववात्सितमेश्वरः तस्य नाभेरबुधपद्मं सहस्रार्कोरुदीदिति सर्वजीवनिकायोगो यत्र स्वयमभूत स्वरान् सोऽनुविष्टो भगवता यास्येते सलिलाशये लोकसंस्थां यथा पूर्वं निर्ममे संस्थया स्वया ससरजच्छायया विद्यां पञ्चपर्वाणमग्रतः तामिश्रमन्धतामिश्रं तमो मोहो महातमः विससर्जात्मनः कायं नाभिनन्दं स्तमोमयं जगृहुर्यक्षरक्षांसि रात्रिं क्षुत्रिडसमुद्भवां क्षुत्रिड्व्यामुपसृष्टास्ते तं जग्धूमविदुद्रुवो मा रक्षतैनं जक्षध्वं मृत्युचोः क्षुत्रिडर्दिताः देवस्थानाः संविघ्नो मामं जक्षत रक्षत अहो मे यक्ष रक्षंसि प्रजायूयं बभूविथ देवता प्रभयाय दिव्यन् प्रमुखतो सृजत
ते आर्षुर्देवयन्तु विसृष्टां तां प्रभामान् देवो देवान् जगन्नतः सृजति स्मातिलोलुपान् तयेनं लोलुपतया मैथुनायाभिपेदिरे ततो हसंस भगवान् न शूरैर्निरपत्रपैः अन्वीयमानस्तरसा क्रुद्धो भीतापरापतत् स उपव्रज्य वरदां प्रपन्नार्ति हरं हरिम् अनुग्रहाय भक्तानां मनोरूपात्मदर्शनं पाहि मां परमात्मांस्ते प्रेषणेनाश्रितं प्रजाः ता इमाय वितुं पापा उपाक्रामन्ति मां प्रभो त्वमेकः किल लोकानां क्लिष्टानां क्लेशनाशनः त्वमेकः क्लेशदस्तेषा मनासन्नापदां तव शोभधार्यास्य कार्पण्यं विविक्ताध्यात्मदर्शनः विमुञ्चात्मतनुं घोरा मृत्युक्तो विमुमोच तां गुणचरणाम्बोजां मदभ्युवललोचनां काञ्चीकलापविलसद् दुकूलछन्नरोदसम् अन्योन्यश्लेषयोत्तुङ्गाय निरन्तरपयोधरां सुनासां सुद्विजां स्निग्धा आसलीलावलोकनां गुहन्तीं व्रीडयात्मानं नीलालकवरोधिनीम् उपलभ्य सुराधर्म सर्वे सम्मोमो स्त्रियम् अहो रूपमहो धैर्य महो ऐश्या नवम्बया मध्ये कामयमानाना मकामेव विशरपति वितर्कयन्तो बहुधा तां सन्ध्यां प्रमदाकृतिम् अभिसम्भाव्य विश्रम्भात् पर्यपृच्छन् कुमेधसान् काशीकस्याशिरम्भोरु कुवार्थस्तेऽत्र भामिनी रूपद्रविडपण्येन दुर्भगान्नो विवादसे या वा काचित् त्वमबले दिष्ट्या सन्दर्शनं तव उत्सूनो शिक्षमाणानां कन्दुकक्रीडया मनः नैकत्र ते जैनिशालिनिजपादपद्मं ग्रन्थ्या मोहकरतलेन पतत पतङ्गं नैकत्र ते जयति शालिनिपादपद्मं ग्रन्थ्या मोहकरतलेन पतत पतङ्गं मध्यं विषेदति प्रियात् स्तनभारवीतं शान्तेव दृष्टिरमला सुशिखा समूहा इति सायन्तनीं सन्ध्या मशुरा प्रमदायतिं प्रलोभयन्तीं जगृहुर्मत्वा मूढाधिया स्त्रियं प्राश्याभावगम्भीरं जिघ्रन्त्यात्मानमात्मनः कान्त्या ससर्ज भगवान् गन्धर्वाप्सरसां गणान् विससर्ज तनुं तां वै ज्योत्स्नां कान्तिमतीं प्रियां तयैव चाददौ प्रीत्या विश्वावशपुरोगमाः सृष्ट्वा भूतपिशाचांश्च भगवानात्मतन्त्रिणां दिग्वाससो मुक्तकेशान् वीक्ष्य चामीलयदृशौ जगृहुस्तद्विशिष्टां तां दृह्मणाख्यं तनुं प्रभो निद्रामिन्द्रियविक्लेदो यया भूतेषु दृश्यते येनोच्छिष्टान् दर्शयन्ति तमुन्मादं प्रचक्षते ऊर्ध्वस्वन्तं मन्यमान आत्मानं भगवानजा साध्यन् गणान् पितृगणान् परोक्षेणासृजत प्रभो त आत्मसर्गं तं कायं पितरा प्रतिपेदिरे साध्येभ्यः पितृभ्यः कवयो यद्वितन्वते सिद्धान् विद्याधरांशैव तिरोधानेन सोऽसृजत् तेभ्यो ददात्तमात्मानं मन्तरदानाख्यमदभुतं स किन्नरान् किं पुरुषान् प्रत्यात्मेनासृजत प्रभो मानयन्नात्मनात्मानं मात्मा वासं विलोकयन् ते तु तज्जगृहो रूपं त्यक्तं यत्परमेष्ठिना मिथुनी भूय गायन्तस्तमेवो शशिकर्मवे
तेन वै भोगवता शयानो बहुचिन्तया सर्गेणोपजिते क्रोधा दुस्सर्जा तदा वपो ये हि यन्तामुत केशा अयस्तिङ्गजगिरे सर्पा प्रसर्पत क्रूरा नागावोरुकन्दरा सात्मानं मन्यमानः कृतकृत्यमिवात्मवो तदा मनुं ससर्जान्ति मनसा लोकभावनं दिव्यसोऽत्यसृजत् स्वीयं पुरं पुरुषमात्मवान् तान् दृष्ट्वा ये पुरा श्रेष्ठा प्रशंस्यो प्रजापतिम् अहो एतद् जगत्स्रष्टा सुकृतं पतते कृतं प्रतिष्ठिता क्रिया यस्मिन् साकमन्न मदामहे तपसा विद्यया युक्तो योगेन सुसमाधिना ऋषीन्द्रऋषिकेश ससर्जावे मतः प्रजाः तेभ्यश्चैकैकशा स्वस्य देयस्यां समदादय यत्तत्समाधियोगर्धि तपो विद्या विरक्तिमत तेभ्यश्चैकैकशा स्वस्य देयस्यां समदादय यत्तत्समाधियोगर्धि तपो विद्या विरक्तिमत। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विंशोऽध्यायः।